श्रीगुरुभ्यो नमः। एक आत्मनः शरीरे भावात् इह देहव्यतिरिक्तस्य आत्मनः सद्भावः समर्थ्यते बन्धमोक्ष अधिकारसिद्धये। न हि देहव्यतिरिक्त आत्मनि परलोकफलाश्चोदनाः न ह्यसति देहव्यतिरिक्त आत्मनि परलोकफलाश्चोदनाः उपपद्येरन् कस्य वा ब्रह्मात्मत्वमुपदिश्येत। देहव्यतिरिक्तः आत्मा नास्ति चेत् परलोकफलकाः चोदनाः परलोकफलकानि कर्माणि निष्फलानि भवेयुः। एवं ब्रह्मणा सह एकत्वं कस्य उपदेष्टव्यं? शरीरस्य उपदेष्टव्यं स्यात्। अतः देहव्यतिरिक्तः आत्मा समर्थनीयः इति। तदेव इदानीम् असम्बद्धो विचारः आरभ्यते इति भाति। असम्बद्ध एव, प्रसङ्गादुच्यते इत्येव वक्तव्यं। प्रसङ्गादित्युक्ते तदपि अत्यन्तं प्रसङ्गादित्येव। अत्र पूर्वस्मिन् अधिकरणे कर्तृर्थत्वं वा पुरुषार्थत्वं वा इति विचारः कृतः खलु। कर्तृर्थत्वं वा पुरुषार्थत्वं वा इत्येव चिन्तनं कृतं। तत्र कर्तृर्थत्वं नास्ति, पुरुषार्थत्वमेव इति सिद्धान्तः कृतः। पुरुषार्थत्वं नाम कोऽर्थः? पुरुषाभीष्टफलकरणमित्यर्थः। वस्तुगत्या तस्य परिष्कारो वर्तते। कर्तृर्थत्वं पुरुषार्थत्वम् इत्यस्य अनयोः मीमांसाशास्त्ररीत्या परिष्कारः वर्तते। शास्त्र अनधीन इष्टसाधनता ज्ञानजन्य इच्छा विषयवृत्ति उद्देश्यता निरूपित विधेयता शालित्वम् इत्यादि। इत्युक्ते तात्पर्यं तावदेव, फलं यत् पुरुषेण साक्षादेव अभीष्टं फलं उद्दिश्य करणत्वेन विधीयते, तद् पुरुषार्थः इति। क्रत्वर्थो नाम क्रतोरङ्गं क्रतुसाद्गुण्याय उपकरिष्यति तावदेव। तर्हि क्रतोः फलं पुरुषार्थो भवति। क्रतुस्तु पुरुषार्थः। क्रतुः पुरुषार्थः इति उच्यते। इदानीं सोमयागः पुरुषार्थः। सोमयागः पुरुषार्थः। एवम् अस्य अभीष्टः वर्तते। तस्य अङ्गानि वर्तन्ते खलु सोमयागस्य, तानि तु सोमयागार्थानि भवन्ति। एवं रीत्या विभागः। अस्तु, कर्तृर्थानि एवं सोमयागाङ्गानि यानि, प्रयाजस्तु नास्ति। एवञ्च प्रयाजस्तु सोमयागे भवति कुतः? सोमयागे याः इष्टयः भवन्ति अङ्गभूताः तदङ्गत्वेन भवन्ति। एवं प्रवर्ग्यादीनि। एवञ्च किं जातम् इत्युक्ते कर्तृर्थत्वं पुरुषार्थत्वम् इति विचार्यते। तत्र पुरुषः इति कः इति विचारः वक्तव्यः। पुरुषः इति अतिरिक्तः नास्ति इति एका शङ्का यदि जायते, तर्हि सः आत्मा शरीरात् अतिरिक्तः इति समर्थनीयम् इति अयं विचारः आरभ्यते इति उच्यते। तर्हि पश्यन्तु कियदिदं प्रासङ्गिकं जातम्। अत्र एकं किं वक्तव्यमस्ति। अस्माकं दृष्ट्या आत्मा शरीरातिरिक्तः इति पूर्वमेव वक्तव्यः विषयः। एतावद्दूरम् आगत्य वक्तव्यो वा इति एवं शङ्का भवति। अथवा अत्र आत्मनः अवस्थात्रयादिकं विचारितम्। सूत्रं नास्ति। सूत्रं तदर्थमेकम् अधिकरणम् आगतं वा? आत्मनः शरीरातिरिक्तत्वं समर्थयितुम् अधिकरणम् आगतं वा? नागतं खलु, न आगतं। तत्र यदि इदम् अधिकरणम् एकं कर्तव्यं, तर्हि आत्मनः अवस्थात्रयनिरूपणादिकमासीत्। आत्मनः परिमाणनिरूपणमासीत्। परिमाणं निरूप्यते। जीवात्मसम्बन्धी अनेके अंशाः निरूपिताः। जीवात्मनः उत्पत्तिनाशादिकमस्ति वा न वा इति विचारः कृतः। तस्मिन् सन्दर्भे जीवात्मा नाम शरीरात् अतिरिक्तः अस्ति वा न वा इति विचारयितुं शक्यते खलु। तत्र अविचार्य अत्र विचार्यते।
असङ्गतं यत्र कुत्रापि उच्यते इत्येव भाति। परन्तु असङ्गतम् इति न वक्तुं शक्यते, प्रसङ्गसङ्गतिः अस्ति इति वक्तव्यं तावदेव। सिद्धवत्कृत्य इत्युक्ते एवं सर्व एतावत्पर्यन्तः विचाराः सर्वे आत्मा शरीरातिरिक्तः अस्ति इति सिद्धवत्कृत्य कृतः विचारः। इदानीं चार्वाकेन सह विवादं कृत्वा शरीरातिरिक्तः आत्मा समर्थनीयः इति तदर्थम् एकम् अधिकरणम् अपेक्ष्यते। तद् यत्र कुत्रापि स्थाप्यते तत्र यत्र कुत्रापि इत्युक्ते वस्तुगत्या साम्प्रदायिकरीत्या अत्र सङ्गतिरेव नास्ति इति न वक्तव्यं। सङ्गतिरस्ति, प्रसङ्गसङ्गतिरस्ति इति मया अहम् एकम् अभिप्रायं वदामि। यद्यपि एवं ग्रन्थे विलिख्य न स्थापयितुं शक्यते, परन्तु सूत्रकारस्तु अयं न पूर्वमीमांसकः सूत्र जैमिनिरपि सङ्गतिविषये तथा नैर्भर्यं न करोति। मध्ये यत्किमपि अधिकरणं दृश्यते एतत् सर्वं एतत् किमर्थम् अत्र आगतं तत्र भवतु एतत् अस्माकं मनसि आयाति, तत्र भवतु तत्र कर्तव्यमासीत् इति, तदेव उचितं स्यात् इति भाति। कुत्रचित् अस्माभिः किञ्चित् उत्तरं वक्तुं शक्यते, कुत्रचित् तथा सम्यक् उत्तरं वक्तुं न शक्यते इत्यपि नास्ति, किञ्चित् उत्तरम् उच्यते तावदेव। तर्हि एवं कुर्वतः सूत्रकारस्य सङ्गतिविषये तथा नैर्भर्यं नास्ति इत्येव अन्ततो गत्वा वक्तव्यं। सङ्गतिविषये तथा नैर्भर्यं नास्ति इत्येव। कर्तव्याः विचाराः यत्र कुत्रचित् क्रियन्ते, तर्हि सूत्रकारस्य किञ्चित् अपाटवं भवति इति आशङ्का आयाति खलु। तत्र किं वक्तव्यं, मया एवम् उच्यते, अत्र सूत्रकारस्य पाठवं वा अपाठं वा इति अत्र इदं नास्ति। यतः सूत्राणि इमानि अनेनैव क्रमेण विरचनीयानि इति कदा नैर्भर्यं कर्तव्यम्। एतेषां सूत्राणां प्रमाणसूत्रत्वेन अस्माभिः उपयोगः क्रियेत चेत्, प्रमाणसूत्रत्वेन उपयोगः न क्रियते, अस्माकम् अत्र न्यायप्रदर्शनपूर्वकं सिद्धान्ताः एतच्छास्त्रीयाः प्रमेयाः वक्तव्याः। प्रमेयानां कथनार्थमेव सूत्राणि आगतानि इत्यपि न, प्रमेयञ्च उच्यते, मुख्यं तु न्यायप्रदर्शनमेव। तर्हि न्यायप्रदर्शनाय यत्र कुत्रचित् वक्तव्यम् इत्येव। यदि इदं अत्र स्यात् तर्हि असङ्गतमुक्तं स्यात्। असङ्गतमिति तु नास्ति, काचन प्रसङ्गसङ्गतिर्वा वक्तुं शक्यते सर्वत्र, असङ्गतम् इति तु नोच्यते। इतोपि उचिततरं तत्र वक्तुं शक्यमासीत्, तत्र किमर्थं नोक्तम् इत्यादिकं मनसि आयाति, भवेत्, आयातु तावदेव। तत्र तेन कापि आपत्तिर्नास्ति, दोषो नास्ति, मनसि आयाति अस्माकम्, अस्तु मनसि आयातु तावदेव, तेन आपत्तिः का। एतेषां किं पौर्वापर्येण सूत्राणि पर्यालोच्यमाने, सूत्रेषु पर्यालोच्यमानेषु एवम् अर्थः प्रतीयते इति नोच्यते केनापि। सूत्रेषु नास्ति वा, सूत्रकारस्य अत्र विशिष्य क्रमकल्पने तथाविधं नैर्भर्यं नोक्तं न जातम्। इदानीं समन्वयाध्यायः इति वर्तते, प्रायेण सर्वेषु समन्वयः निरूप्यते। तत्रापि अन्ततो गत्वा कूलङ्कषरीत्या अन्तः प्रविशामश्चेत् इदमधिकरणम् एतदपेक्षया तत्र कर्तुं शक्यमासीत्। निर्गुणप्रायमिति, किमर्थं प्रायं, सर्वाणि निर्गुणानि अधिकरणानि एकत्रस्मिन् पादे स्थापयितुं शक्यन्ते स्म खलु। इत्युक्ते सत्यम् इत्येव वक्तव्यं, सत्यं न कृतं तावदेव। चितस्य गतिः इति, चितस्य गतिश्चिन्तनीया इत्युक्ते नैर्भर्यं नास्ति इत्येव। नैर्भर्यं नास्ति इत्यस्य का आपत्तिः का, तेन किम् इति पृष्टे तेन किमपि नास्ति, किमपि नास्ति। अन्ततो गत्वा सूत्राणि न्याय उपस्थापनपूर्वकं न्यायस्मारकाणि, उपस्थापनमपि न्यायस्मारणमेव, न्यायस्मारकं सिद्धान्तस्मारकम् इत्येव। विचारस्तु सर्वोपि उपनिषत्सु एव क्रियते। उपनिषद्वाक्यानां पौर्वापर्येण पर्यालोच्यमाने अयमेव अर्थः, तद् अस्माभिः नैर्भर्येण वक्तव्यम्। अत्र पौर्वापर्येण पर्यालोच्यमाने अन्यः अर्थः अत्र नैव प्रतिभाति, तस्मात् अयमेव अर्थः इति तात्पर्यनिरूपणं तत्र कर्तव्यं। सूत्रेषु तु पौर्वापर्येण पर्यालोचनम् इत्यादिकं किमपि नास्ति। उपक्रमोपसंहाराभ्यां सूत्रग्रन्थादेवम् अर्थः प्रतीयते, एतादृशं किमपि नास्ति, किमपि नास्ति। यतः
स्मारकत्वं खलु, स्मृतिस्तु न प्रमा, स्मृतिस्तु न प्रमा, न्यायोपि स्मार्यते इत्येव, न तु अपूर्वतया उपदिश्यते इत्येव। एवञ्च इयं स्थितिः अस्ति। प्रमाणसूत्राणि इति यानि उच्यन्ते तत्रापि कदाचित् पाणिनीयसूत्राणि भवन्ति। तत्र क्रमे किं नियामकमित्युक्ते अनुवृत्तिसौकर्यादिकं पूर्वत्रासिद्धम् इत्यादि व्यवस्थाकल्पनं पौर्वापर्यभावेन तत्र प्राबल्यदौर्बल्यादि निर्णयः बहु आलोचितमस्ति। तत्रापि अस्माभिः केवलं प्रमेयदृष्ट्या पर्यालोच्यते चेत् कदाचित् इदं सूत्रं किमर्थम् अत्र आपतितम् इति भात्येव। परन्तु तत्र विशेषविवक्षा वर्तते। यतः बहु मनसि निधाय पूर्वसूत्रापेक्षया उत्तरसूत्रापेक्षया पूर्वसूत्रम् इत्यादि प्राबल्यदौर्बल्यभावाः तत्र तत्र चिन्त्यन्ते। एतादृशं चिन्तनम् अत्र अस्ति वा? किमपि नास्ति। तस्मात् अनुवृत्तिक्रमानुसारेण अनुवृत्तिक्रमः इति कुत्रचित् लाघवानुसारेण उपयुज्यते, कुत्रचित् अत्रापि उपयुज्यते, तावदेव, तावन्मात्रं। तदपेक्षया अत्र क्रमकल्पने महत् किमपि नैर्भर्यं नास्ति इत्येव। नैर्भर्याभावे कारणमिदम्। अतः सूत्रकारस्य अपाटवम् इत्यादिकं न चिन्तनीयम्। इदं किमर्थं मया विशिष्य उच्यते इत्युक्ते एतद् आलोच्य बहु आक्षेपं कुर्वन्ति माध्वाः। न केवलम् आक्षेपं कुर्वन्ति, आक्षेपं च कृत्वा अतः अस्य अधिकरणस्य इदम् एतादृशविचारः अस्मिन् अधिकरणे नैव प्रसक्तः, नैव कर्तव्यः, अतः अन्यार्थकमेव इदम् इति यत्र कुत्रचित् नयन्ति। तत् दृष्ट्वा न भेतव्यं, तथा नास्ति। यतः अधिकरणे विचारः अयमेव, सूत्रस्य अर्थः यथा कथञ्चित् न परिवर्तनीयः। सङ्गतिर्नास्ति चेत् मास्तु तावदेव। सङ्गतिः या काचन सङ्गतिर्नास्ति इति मा भूत्, तदर्थम् एका सङ्गतिरुच्यते, एतदपेक्षया किमपि नास्ति। अतः सङ्गतिविषये अत एव एवं सङ्गतिं मया विशिष्य सङ्गतिम् अनुक्त्वैव अग्रे अग्रे गतं। काचन सङ्गतिर्वक्तव्या खलु, अत्र व्याख्यानेषु दृश्यते, वाक्यार्थकाले उच्यताम् इत्यपेक्षया तत्र बहु सङ्गतिविषये कोटिक्रमेण चर्चां कर्तुम् अत्र अवकाशो नास्ति इत्येव। तेन किमपि सूत्रकारस्य अपाटनं भवति, अधिकरणस्य अन्यपरतया नयनं कर्तव्यम्। अयं विचारः एव न क्रियते। नास्ति वा? अत्र व्याख्यानेषु पश्यन्तु, अयं उच्यन्ते सङ्गतिः कस्मिंश्चित् व्याख्याने इयं सङ्गतिः, अन्यस्मिन् व्याख्याने अन्या सङ्गतिः। अस्तु, यत् भवतां रमणीयं भाति तदुच्यतां। वाक्यार्थकाले सङ्गतिर्वक्तव्या इति एकम् अनुष्ठानमस्ति, तदर्थं यत् सम्यक् भाति यत् उपनिषत्सु द्रष्टव्या। उपनिषदि सङ्गतिर्नाम किं? पौर्वपर्यं खलु। इदं वाक्यं समाप्य इदं वाक्यं कुतः आगतम् अवश्यं वक्तव्यं। तत्रापि कुत्रचित् न लभ्यते, कुत्रचित् न लभ्यते, एकस्मिन् प्रकरणे द्रष्टव्यम्। तत् किं भवति, अपौरुषे ग्रन्थेपि यद्यपि इच्छा नास्ति तथापि विवक्षितगुणोपपत्तेश्च इत्यत्र यः न्यायः उच्यते, विवक्षितं नाम कश्चित् वक्ता बुद्धिपूर्वकं यत् उपादेयं भवति, पौर्वापर्येण तात्पर्यनिर्णयकाले चिन्तनं क्रियते। तत्रापि पश्यन्तु, प्रकरणानां पौर्वापर्ये तथा किमपि नियामकं न वक्तुं शक्यते। छान्दोग्ये षष्ठाध्याये यः विचारः क्रियते सः पञ्चमाध्याये कुतो न कृतः इति एवं प्रष्टुं न शक्यते। एकस्मिन् प्रकरणे इदं समाप्य इदं वाक्यम् आगतं, तत्र कश्चित् क्रमः चिन्तयितुं शक्यते। तत्रापि प्रसङ्गात् आगताः ये विषयाः ते तथैव त्यक्तव्याः, प्रसङ्गात् आगताः इत्येव। एतत् सर्वं सर्वत्र सम्भवति, पौरुषेषु ग्रन्थेषु अपि सम्भवति। परन्तु पौरुषेषु ग्रन्थेषु अस्माभिः किञ्चित् पुरुषस्य अकौशलमिति प्रष्टुं शक्यते इति कृत्वा तथा उच्यते तावदेव। तदपि यत्र सङ्गतौ नैर्भर्यमस्ति तत्रैव वक्तव्यम्, अन्यत्र तु प्रष्टुं न शक्यते इति कृत्वा इदम् अधिकरणम् अत्र कुतः प्रविष्टम् इति तु बुद्धौ आगच्छति अस्माकं। परन्तु तत्र तद्वशात् खेदः न प्राप्तव्यः, परकीयम् आक्षेपं श्रुत्वा न भेतव्यं च, एतदर्थं मया उच्यते तावदेव। इदानीम् अत्र महान् विचारः क्रियते वा इति पृष्टे भाष्यकारे महान् विचारः कोऽपि न क्रियते। व्याख्यानेषु शरीरातिरिक्तम् आत्मानं समर्थयितुम् अनेके अंशाः उच्यन्ते। तत्रैव
पश्चात् द्रष्टुं शक्यन्ते। अहं तु केवलं पङ्क्तिं योजयामि इदानीं भाष्ये। अन्या एका आशङ्का इदानीं क्रियते, ननु शास्त्रप्रमुखे एव प्रथमे पादे शास्त्रफल उपभोगयोग्यस्य देहव्यतिरिक्तस्य आत्मनः अस्तित्वमुक्तं। सत्यमुक्तं भाष्यकृता, न तु तत्र आत्मास्तित्वे सूत्रमस्ति, इह तु स्वयमेव सूत्रकृता तदस्तित्वम् आक्षेपपुरस्सरं प्रतिष्ठापितम्। किमुच्यते? शास्त्रप्रमुखे, शास्त्रस्य आरम्भे एव प्रथमे पादे शास्त्रफल उपभोगयोग्यस्य देहव्यतिरिक्तस्य आत्मनः अस्तित्वमुक्तं। कुत्र उक्तं? देहातिरिक्तस्य आत्मनः अस्तित्वं समर्थितं वा शास्त्रस्य आरम्भे? इत्युक्ते शास्त्रशब्देन अत्र पूर्वमीमांसा उच्यते। तस्य आरम्भे शाबरभाष्ये शरीरातिरिक्तः आत्मा समर्थितः वर्तते। शरीरातिरिक्तम् आत्मानम् अज्ञात्वा कर्मसु अधिकारो न भवति। वैदिकेषु कर्मसु देहान्तरोपभोग्येषु कर्मसु अधिकारो न भवति इति कृत्वा अधिकारसिद्ध्यर्थं शबरस्वामिना शरीरातिरिक्तः आत्मा समर्थितः। तदादाय इदानीं पृच्छति, तर्हि तत्रैव समर्थनं कृतं खलु, किमर्थं पुनः अत्र समर्थनीयम् इति। शास्त्रप्रमुखे एव प्रथमे पादे तर्कपादे शास्त्रफल उपभोगयोग्यस्य शास्त्रस्य फलं नाम परम्परया फलं। शास्त्रस्य फलं नाम शास्त्रेण विहितस्य कर्मणः फलं। तस्य उपभोगयोग्यः यः आत्मा सः देहव्यतिरिक्तः भवेत् इति कृत्वा तस्य आत्मनः अस्तित्वमुक्तम् इति चेत् तर्हि पुनः किमर्थम् अत्र वक्तव्यम् इति चेत् सत्यमुक्तं भाष्यकृता खलु उक्तं, न तु तत्र पूर्वमीमांसायाम् आत्मास्तित्वे सूत्रमस्ति, इह तु स्वयमेव सूत्रकृता तदस्तित्वम् आक्षेपपुरस्सरं प्रतिष्ठापितं। सूत्रं तु अत्रैव अस्ति। शास्त्रयोनित्वाधिकरणे शरीरातिरिक्तः आत्मा अस्ति इति अस्ति वा न वा इति सन्देहः। प्रसङ्गात् उक्तं स्यात्, बहुत्र उक्तं स्यात्। शरीरातिरिक्तः आत्मा उक्तो वा न वा इति पृष्टे बहुत्र उक्तः। तद् मनसि निधाय एव शास्त्रम् आरब्धमपि, परन्तु तद् समर्थनाय अधिकरणम् आसीत् वा? अधिकरणम् आसीत् वा इति पृष्टे भवता अधिकरणम् आसीत् अस्ति वा न वा इति पृष्टे भवता इदं चिन्तनीयं, कस्मिन्नपि अधिकरणे शरीरातिरिक्तः आत्मा अस्ति न वा? नास्ति इति पूर्वपक्षः, अस्ति इति सिद्धान्तः, एवं रीत्या एकम् अधिकरणं प्रवृत्तं वा? न प्रवृत्तं, सूत्रमपि नास्ति। अतः तदर्थम् एकः विषयः अस्ति। सत्यं, तत्र शरीरातिरिक्तः आत्मा समर्थितो भवति इत्युक्ते तस्य वाक्यस्य तात्पर्यनिर्णयः कृतः, ज्ञायते खलु। शरीरातिरिक्तः आत्मा समर्थितो सोऽपि समर्थनीयः एयं प्रेते इति पृष्टत्वात् इत्युक्तं। तर्हि तत् समर्थनाय तद् अधिकरणं तदर्थं समर्थनाय आगतं वा? न, सः तत्र उपनिषदा समर्थनीयः कश्चन विषयो वर्तते, तत् प्रतिपादनाय इदं वाक्यम् उपयुज्यते इति कृत्वा इति उच्यते। इति कृत्वा इत्यस्य कोऽर्थः? इति कृत्वा तद् अधिकरणं शरीरातिरिक्तस्य आत्मनः समर्थनार्थम् इति कोऽपि वदति वा? गुहां प्रविष्टाधिकरणे किं विचार्यते? शरीरातिरिक्तः आत्मा अस्ति न वा इति विचार्यते इति कोऽपि वदति वा? कोऽपि पण्डितः तथा वदति वा? न वदति, तावदेव। तर्हि तस्य अधिकरणस्य तात्पर्यं तत्र नास्ति। एवमेव। तर्हि इदम् अधिकरणं तथा न, इदम् अधिकरणं तदर्थमेव प्रवृत्तम् इति। एवञ्च शरीर अतिरिक्तः आत्मा अस्ति इति समर्थनाय या काचन युक्तिः अनुसन्धेया सा सर्वा अपि अस्मिन् अधिकरणे स्थापनीया इत्येव। इह तु स्वयमेव सूत्रकृता तदस्तित्वम् आक्षेपपुरस्सरं प्रतिष्ठापितं। तदर्थं न्यायः वक्तव्यः शरीरातिरिक्तस्य आत्मनः समर्थनार्थं। तदर्थम् इदम् अधिकरणम् आरभ्यते। इत एव च आदृश्य आचार्येण शबरस्वामिना प्रमाणलक्षणे वर्णितम्। इतः एव अत्र उच्यमानं विषयं स्वीकृत्य शबरस्वामिना तत्र वर्णितम्।
एतत् सूत्रं दृष्ट्वा ओ एवम् अनेन न्यायेन समर्थनीयम् इति ज्ञात्वा शबरस्वामी तत्र लिखति इति तत् सत्यमेव यतः अत्र उच्यमाना युक्तिरेव तत्र उच्यते प्रमाणलक्षणे वर्णितम् अत एव च भगवता उपवर्षेण प्रथमे तन्त्रे अभिधानप्रसक्तौ शारीरके वक्ष्यामः इति उद्धारकृतः इति शारीरके वक्ष्यामः शरीरातिरिक्तम् आत्मतत्त्वं शारीरके वक्ष्यामः इति भगवता उपवर्षेण तत्र वृत्तिकारः जैमिनीयसूत्राणां वृत्तिकारः उपवर्षः तैः अस्ति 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 एवञ्च वेदान्तसूत्राणामपि वृत्तिः तैः लिखिता जैमिनीयसूत्राणामपि वृत्तिः लिखिता तत्र जैमिनीयसूत्राणां वृत्तिलेखनकाले शरीरातिरिक्तः आत्मा अस्ति वा इति आक्षेपम् उद्भाव्य अवश्यमस्ति शारीरके वक्ष्यामः इति शारीरके वक्ष्यामः शारीरकसूत्राणि इति एतेषां सूत्राणां तदानीमपि नाम वर्तते शारीरके वक्ष्यामः इति तत्र वृत्तिग्रन्थे लिखितम् इति उद्धारकृतः इह च इदं चोदनालक्षणेषु उपासनेषु विचार्यमाणेषु आत्मास्तित्वं विचार्यते कृत्स्नशास्त्रशेषत्वप्रदर्शनाय कृत्स्नस्य शास्त्रस्य पूर्वमीमांसाशास्त्रस्य उत्तरमीमांसाशास्त्रस्य च कृत्स्नं शास्त्रं नाम शास्त्रं नाम इदमेव द्वयमेव शास्त्रम् एवं शास्त्रशब्देन अभिधेयं कृत्स्नं न्यायशास्त्रं न पूर्वमीमांसा उत्तरमीमांसा वेद खलु शास्त्रं वेदार्थविचारं रूपत्वात् इदमेव शास्त्रं शास्त्रशब्देन मुख्यया वृत्त्या वेदः उच्यते खलु वेदः शास्त्रं शासनात् शास्त्रम् उच्यते इति शास्त्रशब्दस्य मुख्यार्थः वेदः एतत् द्वयं वेदार्थविचारात्मकं वेदार्थविचाररूपम् इति कृत्वा इदमपि अन्यत् सर्वं तद् उपयोगितया उपायः इत्येव एतस्य सामग्री इत्येव तस्मात् कृत्स्नशास्त्रं नाम पूर्वमीमांसाशास्त्रम् उत्तरमीमांसाशास्त्रम् उभयोरपि उपयोगाय अत्र इदानीम् इदं विचार्यते अपि च पूर्वस्मिन् अधिकरणे इत्युक्ते इदानीं शास्त्रसङ्गति शास्त्रद्वयेपि अस्य उपयोगो वर्तते इति उक्त्वा विचार्यते पूर्वाधिकरणेन सङ्गतिरस्ति वा इति पृष्टे तदपि अस्ति अपि च पूर्वस्मिन् अधिकरणे प्रकरण उत्कर्षाभ्युपगमेन मनश्चिदादीनां पुरुषार्थत्वं वर्णितम् प्रकरणात् उत्कर्षं कृत्वा मनश्चिदादीनाम् अग्नीनां पुरुषार्थत्वमेव न तु कर्तृर्थत्वम् इति निरूपितम् कोऽसौ पुरुषः यदर्थाः एते मनश्चिदादयः इत्यस्यां प्रसक्तौ देहव्यतिरिक्तस्य आत्मनः अस्तित्वम् उच्यते तद् असङ्गतिः प्रदर्श्यते यतः अत्यन्तम् असङ्गतम् इदम् इति अस्माकमेव आशङ्का भवति किल अतः भाष्यकारेणेव उच्यते तदस्तित्वापे आक्षेपार्थं च इदम् आदिमं सूत्रम् इदम् आदिमं सूत्रं तु पूर्वपक्षसूत्रम् एकः आत्मनः इति न एके आत्मनः शरीरे भावात् किमपि शोधनीयं नास्ति एके इति छेदः कर्तव्यः अत्र एके इत्युक्ते देहमात्रात्मवादिनः देहमात्रात्मदर्शिनः चार्वाकाः लोकायतिकाः द्वैथापि अस्ति देहव्यतिरिक्तस्य आत्मनः अभावं मन्यमानाः समस्तव्यस्तेषु बाह्येषु पृथिव्यादिषु अदृष्टमपि चैतन्यं शरीर आकारपरिणतेषु भूतेषु स्यात् इति सम्भावयन्तः तेभ्यश्चैतन्यं मदशक्तिवत् विज्ञानं चैतन्यविशिष्टः कायः पुरुषः इति च आहुः चार्वाकाः किम् आहुः इति प्रसिद्धम् अस्माकम् एके आहुः आत्मनः अभावं मन्यमानाः एके चार्वाकाः आत्मनः देहव्यतिरिक्तस्य आत्मनः अभावं मन्यमानाः किम् आहुः समस्तव्यस्तेषु बाह्येषु पृथिव्यादिषु अदृष्टमपि चैतन्यं शरीराकारपरिणतेषु भूतेषु स्यात् भूतेषु प्रत्येकं दृश्यमानेषु चैतन्यं नाम ज्ञानं नास्ति प्रत्यक्षतः नानुभूयते
परन्तु शरीराकारेण यदा परिणामो भवति परिणामकृतः अयं विशेषः शरीरे चैतन्यं भवति शरीराकारेण परिणतेषु भूतेषु चैतन्यम् उत्पत्स्यते इति सम्भावयन्तः तेभ्यश्चैतन्यं भूतेभ्य एव चैतन्यं मदशक्तिवत् विज्ञानं तेभ्यश्चैतन्यं मदशक्तिवत् विज्ञानं विज्ञानं चैतन्यं नाम विज्ञानं तेभ्यः भूतेभ्यः भवति शरीरे भावात् इति एके आत्मनः शरीरातिरिक्तः स्य आत्मनः अभावं मन्यमानाः एके शरीरे भावात् शरीरस्यैव आत्मत्वं मन्यन्ते इति एवं शरीरे भावात् इत्युक्ते शरीराकारेण परिणतेषु भूतेषु परिणममानेषु भूतेषु हेतुं व्याचक्षते शरीरे भावात् इति अग्रे शरीरे भावात् इत्यस्य योजनं न कृतम् अग्रे करिष्यते हेतुं व्याचक्षते शरीरे भावात् इति सूत्रस्य योजनम् अग्रे वर्तते आदौ एके चार्वाकाः आत्मनः शरीरातिरिक्तत्वं शरीरापेक्षया अभावं शरीरातिरिक्तस्य आत्मनः अभावं मन्यमानाः किं वदन्ति शरीराकारेण परिणतेषु भूतेष्वेव चैतन्यं तद्विशिष्टः तादृशचैतन्यविशिष्टः कायपुरुषः इति वदन्ति इति स्वयमेव योजनीयं न स्वर्गगमनाय अपवर्गगमनाय वा समर्थो देहव्यतिरिक्तः आत्मा अस्ति स्वर्गभाक् अथवा मोक्षभाक् कश्चन आत्मा नास्त्येव यत्कृतं चैतन्यं देहे स्यात् तत् आत्मसम्बन्धी चैतन्यं नाम तद्देहे भवति इति यत् भवता वक्तव्यं तद् वक्तुं न शक्यते देह एव तु चेतनश्च आत्मा चेति प्रतिजानते देह एव चेतनः आत्मा चेतनः देहः आत्मा इति मृतदेहस्तु आत्मा न चेतनो देहः आत्मा चैतन्यविशिष्टशरीरः देहः आत्मा इति प्रतिजानते हेतुञ्च आचक्षते शरीरे भावात् इति सूत्रयोजनं शरीरे भावात् अन्वयव्यतिरेकं यद्धि यस्मिन् सति भवति असति च न भवति तत् तद्धर्मत्वेन अध्यवसीयते यथा अग्निधर्म औष्ण्यप्रकाशौ अग्निधर्मौ यद्धि यस्मिन् सति भवति असति च न भवति तत् तद्धर्मत्वेन अध्यवसीयते शरीरे सति भवति असति शरीरे न भवति तत् तद्धर्मत्वेन अध्यवसीयते उत्सर्गतः अग्निधर्मः धर्मौ औष्ण्यप्रकाशौ अग्नौ सति भवति अग्नौ असति न भवति इति प्राणचेष्टा चैतन्यस्मृत्यादयश्च आत्मधर्मत्वेन अभिमताः आत्मवादिनां एवम् आत्मवादिनः आत्मधर्मत्वेन इत्युक्ते इदानीं नैयायिकाः प्राणादीनाम् आत्मनि समवायसम्बन्धेन प्राणो वर्तते इति न वदन्ति चेष्टा आत्मनि वर्तते इति न वदन्ति परन्तु आत्मधर्मत्वं नाम विवक्षा का आत्मप्रयुक्तत्वम् आत्मनि चैतन्ये सति चैतन्यम् आत्मधर्मः आत्मनि चैतन्ये सति यद्यद्भवति तत्सर्वम् अत्र आत्मधर्मः इत्यनेन गृह्यते शरीरे प्राणसञ्चारः शरीरे प्राणसञ्चारः आत्मनो लिङ्गम् उच्यते खलु आत्मनः अनुमापकं किं भवति प्राणसञ्चारः घटादिषु आत्मा नास्ति ततः प्राणसञ्चारो नास्ति आत्मा नास्ति इत्यस्य कोऽर्थः सुखदुःखानुभवान् आत्मा नास्ति चेतनः आत्मा नास्ति नैयायिकाः अपि किं वदन्ति घटादिषु आत्मा नास्ति इति न वदन्ति आत्मसम्बन्धो वर्तते आत्मा वर्तते इति न आत्मसम्बन्धो वर्तते विभुत्वात् आत्मनः परन्तु चेतनः आत्मा अस्ति वा चेतनः आत्मा नाम चैतन्यविशिष्टरूपेण अस्ति वा चैतन्यविशिष्टरूपेण नास्ति शरीरावच्छिन्ने आत्मन्येव चैतन्यं जायते इति कृत्वा तत्र किं लिङ्गम् इत्युक्ते कदा स्यात् खलु कदाचित् घटस्यापि चेतनत्वं स्यात् इत्युक्ते न भवति लिङ्गं वक्तव्यं लिङ्गं नास्ति किं लिङ्गं नास्ति इत्युक्ते प्राणसञ्चारो नास्ति
प्राणसञ्चारो नास्ति, चेष्टा नास्ति। एवञ्च प्राणसञ्चारः चेष्टा इत्येतद्वयं बाह्यं लिङ्गं ज्ञानवत्वे सूक्ष्मरूपेण दृश्यते इति वक्तुं शक्यते। चेष्टा दृश्यते, चेष्टा दृश्यते, प्राणसञ्चारो न दृश्यते चेदपि चेष्टा दृश्यते। द्वयोरन्यतरं लिङ्गं पर्याप्तं। चेष्टा न दृश्यते वा? दृश्यते। तन्न अनुकूल स्वस्य वृद्ध्यर्थम् आनुकूल्यं दृष्ट्वा प्रवर्तते, प्रातिकूल्ये सति निवर्तते। एतत् खलु लिङ्गं। तत्र सूर्यस्य प्रकाशम् अभिमुखीकृत्य वर्धते लतादिकं। महतः अश्वत्थवृक्षस्य तत्र मूलं यत्र जलमयप्रदेशः तदानुकूल्येन आगच्छति। समीपे जलाशयो वर्तते, यदि समीपे जलाशयो वर्तते स्वयमेव तस्य मूलं तत्प्रदेशं प्रति आगच्छति। यत् सर्वं चेष्टारूपेण ग्रहीतुं चेष्टैव सा चेष्टैव। झटिति अस्माभिः न दृश्यते तावदेव, क्रमेण दृश्यते। तस्मात् अयोगोलकमयस्कान्तं दृष्ट्वा गच्छति इति अस्ति। एवं तेन किं भवति? तद् नाम तेन अयोगोलकस्य किं सत्यं समीचीनं, प्रश्नः समीचीनः। तत् शरीरातिरिक्तम् एवमेव चेतनाचेतनवैलक्षण्यं विशिष्य वक्तव्यमेव। एतत् केवलम् एकेन लिङ्गेन न सम्भवति। पश्यामः, तद्विषये विस्तरेण वक्तव्यं चेत् विस्तरेण आलोचयितुं शक्यते। व्याख्याने अस्ति, अपेक्षते चेत् पश्यामः। यतः तत्र विचारः आरभ्यते चेत् बहु अग्रे गन्तव्यम्। इदानीम् अधिकरणं समापयामि। प्रायेण इदं प्रसिद्धम् आस्तिकग्रन्थेषु। प्राणः, प्राणसञ्चारः, चेष्टा, एतद्वयं लिङ्गम् इति प्रदर्श्यते। चैतन्यं स्मृत्यादेश्च आत्मधर्मत्वेन चैतन्यं स्वयमेव ज्ञायते। ज्ञानम् अस्ति वा न वा इति स्वयमेव ज्ञायते। स्मृतिः, स्मृत्यादेश्च, स्मृतिर्नाम किं ज्ञानविशेष एव। स्मृत्यादयः इत्यनेन अन्ये केचन स्वयमेव अवगम्यमानाः सुखदुःखादयश्च सर्वे गृह्यन्ते। आत्मधर्मत्वेन अभिमताः आत्मवादिनां ये भवन्ति तेपि अन्तरेव देहे उपलभ्यमानाः बहिश्च अनुपलभ्यमानाः असिद्धे देहव्यतिरिक्ते धर्मिणि देहधर्मा एव भवितुमर्हन्ति इति। देहस्य अन्तः खलु एते उपलभ्यन्ते। प्राणसञ्चारो वा, चेष्टा वा, चैतन्यं वा, स्मृतिर्वा, सुखं वा दुःखं वा सर्वम् अन्तरेव देहे उपलभ्यमानाः बहिश्च अनुपलभ्यमानाः असिद्धे देहव्यतिरिक्ते धर्मिणि। देहव्यतिरिक्तः यदि कश्चन न स्यात् तर्हि नोपलभ्यते। सत्यं, देहव्यतिरिक्ते धर्मिणि असिद्धे देहधर्माः एव भवितुमर्हन्ति। चार्वाकः वदति देहव्यतिरिक्तः कश्चन पदार्थः नोपलभ्यते, देहस्तु उपलभ्यते, एते धर्माश्च उपलभ्यन्ते। तर्हि ते धर्माः देहस्यैव भवन्ति, न तु तद् अतिरिक्तस्य कस्यचित्। देहापेक्षया अतिरिक्तः कश्चन अस्ति इति वक्तव्यं चेत् सः अतिरिक्तः प्रत्यक्षेण उपलब्धव्यः। प्रत्यक्षं खलु प्रमाणं। प्रत्यक्षेण किमपि नोपलभ्यते, देहे एव उपलभ्यते। एते धर्माश्च उपलभ्यन्ते, देहे सति उपलभ्यन्ते, देहस्य अभावे नोपलभ्यन्ते। तर्हि एते देहस्यैव धर्माः भवन्ति। तस्मात् अव्यतिरेको देहादात्मनः इति। आत्मा नाम देह एव इति समर्थयितुं शक्यते इति। अत्र देहे सति उपलभ्यन्ते इत्यस्यापि अर्थः कः? देहे सत्यपि सुषुप्त्यादिदशायां नोपलभ्यन्ते इति। देहे सत्यपि सुषुप्त्यादिदशायां चैतन्यं नोपलभ्यते, स्वस्यैव नोपलभ्यते। तत् कस्मात् कारणात् इति पृष्टे सामग्री अभावात् इति वक्तुं शक्यते। अन्वयव्यतिरेकाभ्यां निर्णयः तावानेव। प्रत्यक्षप्रमाणम् अन्ततो गत्वा कुत्र उपयुज्यते? प्रत्यक्षमेकमेव प्रमाणम्।
अन्वयव्यतिरेकाभ्याम् अन्वयव्यतिरेकाभ्याम् किं भवति प्रत्यक्षं दृढीक्रियते तावदेव अनुमानमिति किञ्चित् स्वतन्त्रं प्रमाणम् एतेषां नास्ति एव प्रत्यक्षेण तु अतिरिक्तः कोऽपि पदार्थः नोपलभ्यते प्रत्यक्षेण तु देह एव उपलभ्यते ये धर्माः भवता आत्मधर्मत्वेन सङ्कीर्त्यमानाः उपलभ्यन्ते ते देहापेक्षया अतिरिक्तस्य अन्यस्य इति वक्तव्यं चेत् अन्यः कः कदापि नोपलभ्यन्ते देहे सति तु उपलभ्यन्ते देहे सति तु प्रायेण उपलभ्यन्ते इत्येव प्रायेण उपलभ्यन्ते इत्येव तर्हि देहस्यैव धर्मः इति उत्सर्गतः प्राप्तम् इतः परं शङ्का का भवति देहे सत्यपि कदाचित् नोपलभ्यन्ते खलु सुषुप्त्यादिदशायामिति मरणानन्तरं नोपलभ्यन्ते खलु शवशरीरे नोपलभ्यन्ते खलु इत्यादि प्रश्नाः भवन्ति तत् कथं तत्र सामग्रीवैकल्यात् परिहर्तव्यं लाघवेन चैतन्यस्य उत्पत्त्यर्थं या सामग्री प्रमाणसञ्चारादिरूपा सा नास्ति सुषुप्तिदशायां मृतिदशायामपि नास्ति कुतो नास्ति इति पृष्टे प्रमाणव्यापारस्य कृते तत्र सामर्थ्यं नष्टं तस्य सङ्घातस्य सामर्थ्ये नष्टे ततः परं न भवति सुलभं समाधानं चैतन्यं नास्ति तावता समाप्तम् लोके सामर्थ्यस्य वैलक्षण्यं परिणामविशेषः कश्चित् परिणामविशेषः आसीत् एतावत्पर्यन्तं सः स्थितः सः परिणामविशेषः विघटितः इदानीं प्रकारान्तरं प्राप्नोति इदानीं सामग्री नास्ति सामग्र्यभावे चैतन्यं ज्ञानं नोत्पद्यते एतावदेव एतदपेक्षया अतिरिक्तं किमपि विचारणीयं नास्ति तस्मात् आत्मा इत्युच्यते सः देह एव इत्येवं पूर्वपक्षः एवम् अदृष्टः पदार्थः एव नास्ति यत् प्रत्यक्षेण उपलभ्यते तदेव स्वीक्रियते तत्र किं भवति इन्द्रियं गोलकमेव इन्द्रियं गोलकापेक्षया अतिरिक्तम् इन्द्रियं नास्ति एवमेव अन्वयव्यतिरेकयोः कः उपयोगः क्रियते इत्युक्ते प्रत्यक्षेण दृष्टस्य कस्यचित् समर्थनाय सत्यामपेक्षायां क्रियते तावदेव अनुमानमिति स्वतन्त्रं प्रमाणं न प्रत्यक्षदृष्टाभ्याम् अन्वयव्यतिरेकाभ्यां यत्किञ्चित् अनुमीयते तदनुमातुं शक्यते अनुमानं स्वतन्त्रं प्रमाणं न इति कथनस्य आशयकः अनुमानं तु व्याप्तिज्ञानमूलकं व्याप्तिस्तु प्रत्यक्षेण गृहीता व्याप्तिः यत्र क्वचिदपि व्यभिचारो नास्ति तादृशेन प्रत्यक्षेण गृह्यमाणया व्याप्त्या यदनुमानं क्रियते तदनुमानं स्वीकर्तुं शक्यते अन्यादृशम् अनुमानं स्वीकर्तुं न शक्यते तर्हि इदानीं किं भवति प्रत्यक्षमेव एकं प्रमाणम् इति स्थिते तेन सह चार्वाकेण सह विवादः कथं कर्तव्यः इत्यपि भाष्यकारैः उच्यते भाष्यकारैः अत्र खण्डनाय किं क्रियते इति पश्यन्तु पठित्वा वदामि एवं प्राप्ते ब्रूमः तद्भावाभावित्वा न तु उपलब्धिवत् इति सूत्रकारेण भाष्यकारेण च वस्तुगत्या अत्र यदा पठामः सम्यक् खण्डनमेव न कृतम् इति प्रतीयते तत्र एकं कारणमस्ति नत्वेतदस्ति यदुक्तम् अव्यतिरेको देहादात्मनः इति देहादात्मनः अव्यतिरेकः इति यदुक्तं तन्नास्ति इत्युक्ते देह एव आत्मा इति यदुक्तं तन्नास्ति व्यतिरेक एव अस्य देहात् भवितुमर्हति आत्मनः तद्भाव अभावित्वात् तद्भावभावित्वादिति पूर्वपक्षः कृतः हेतुः उक्तः सः हेतुः विरुद्धः इत्युक्ते तद्भावभावित्वं नास्त्येव विरुद्धो न स्वरूपासिद्धो हेतुः इति उच्यते तद्भावभावित्वादिति भवता उक्तं खलु तदपि नास्ति इत्युक्तम् यदि देहभावे भावात् देहधर्मत्वम् आत्मधर्माणां मन्येत ततः देहभावे अपि अभावात् तद्धर्मत्वम् अतद्धर्मत्वमेव एतेषां किं न मन्येत देहभावे भावात् इति भवता उक्तम्
अहं वदामि देहभावे अभावात् इति वदामि। देहो वर्तते परन्तु चैतन्यं नोपलभ्यते। शरीरस्य न चैतन्यं मृतेषु विभिचारतः इति उक्तं खलु कारिकायां। शरीरम् उपलभ्यते तत्र चैतन्यं नोपलभ्यते, चेष्टा नोपलभ्यते, चैतन्यस्य लिङ्गं किमपि नोपलभ्यते। अन्यथापि चैतन्यम् अन्यस्य चैतन्यम् अन्यस्य उपलभ्यते वा इति प्रष्टव्यम्। अन्यदीयं ज्ञानम् अन्यस्य नोपलभ्यते एव सत्यं, परन्तु तदनुमापकं लिङ्गं वा उपलब्धव्यं खलु, तदपि नोपलभ्यते। त्वयापि किं परं प्रति समर्थयितुम् अनुमानमेव वक्तव्यं। परं प्रति समर्थयितुम् अनुमानमेव वक्तव्यं, परेण अभ्युपगतम् इति रीत्या। परन्तु मया त्वां प्रति वक्तुं किं क्रियते, प्रत्यक्षेण त्वया निर्धारणं कर्तव्यं, तदपि कर्तुं न शक्यते इत्येव उच्यते। संशये पर्यवसानं क्रियते। त्वया प्रत्यक्षेण यद् उपलभ्यते तदेव खलु विश्वसनीयं, तदेव खलु स्वीकर्तव्यम्। अनुमानं तु सम्भावनाजननाय इत्येव त्वया वक्तव्यम्। अयं विशेषः ज्ञातव्यः। अनुमानप्रमाणस्य उपयोगस्तु चार्वाकेणापि क्रियते, परन्तु किमर्थं सम्भावनाजननाय इत्येव वक्तव्यं। सम्भावनामात्रेण सर्वोपि लोकव्यवहारः इति अस्माभिरुच्यते खलु, नैयायिकानामपि चार्वाकाणामपि सम्मतं। सर्वोपि तर्कः अप्रतिष्ठितः इति चार्वाकाणां मतं। चार्वाकाणां मतं तथैव, अस्माकं मतं तथा न। सर्वोपि तर्कः अप्रतिष्ठितः इति उक्तं वा भाष्यकारेण, सूत्रकारेण नोक्तं। न हि कश्चिदपि तर्कः अप्रतिष्ठितः इति वक्तुं शक्यं। तर्कस्य अप्रतिष्ठितत्वमपि तर्केणैव खलु उच्यते। अतः कश्चित् तर्कस्तु प्रतिष्ठितो भवितुमर्हति इत्येव उक्तं। सर्वोपि तर्कः अप्रतिष्ठितः इति वेदान्तिना नोक्तं। वेदान्तिनां मतमिति बहवः अन्यथा भ्रान्ताः, अन्यथा गृहीतवन्तः। सर्वोपि तर्कः अप्रतिष्ठितः इति चार्वाकाणां मतं। यतः अनुमानं केवलं सम्भावनामेव जनयति, न निर्णयं न जनयति इति वदन्ति। अस्माभिस्तु स्वतःप्रामाण्यवादिभिः किमुच्यते, असति बाधके अन्वयव्यतिरेकाभ्यां जायमानः निर्णयोऽपि निर्णय एव, निर्णय एव। यद्यपि सम्भावना एव कर्तुं शक्येत, भवतु नाम, अथापि तत्र उत्पद्यमानं ज्ञानम् असत्याम् अप्रामाण्यशङ्कायां प्रमा इत्येव खलु लिख्यते। निश्चयात्मकमेव जायते, तावदेव। तावता लोकव्यवहारः निर्वोढुं शक्यते इति सम्यगेव। तत् प्रमाणेन निश्चीयते वा इति पृष्टे, प्रमाणेन निश्चीयते इत्यस्य एतावानेव अर्थः इति। प्रमाणेन निश्चीयते इत्यस्य एतावानेव अर्थः इति। चार्वाकस्य स्थितिः कथं, प्रमाणेन निश्चीयते इत्यस्य प्रत्यक्षप्रमाणस्य किमपि शृङ्गमस्ति इति सा मन्यते। प्रत्यक्षप्रमाणेन सम्यक् निश्चेतुं शक्यते, अनुमानेन प्रमाणेन तु तथा न, केवलं सम्भावना एव जनयितुं शक्यते। सा सम्भावनापि प्रत्यक्षप्रमाणस्य यावत्पर्यन्तं यावदुपयुज्यते तावत् स्वीक्रियते इत्येव। अस्माभिः किमुक्तं, तथा न प्रतिष्ठिताः तर्काः लोके अनेके भवितुमर्हन्ति, परन्तु सर्वं तर्केण निर्णेतुं न शक्यते। जगतः कारणं किं, जगत्कारणं किमिति पृष्टे तदपि तर्केण निर्णेतुं शक्यते इति न मन्तव्यम्। तत्र कश्चित् तर्कः क्वचित् विषये अप्रतिष्ठितो भवति, बहुषु विषयेषु प्रतिष्ठितो भवति। यतः अतिगम्भीरमिदं भावयाथात्म्यं न अनुमानमात्रेण निर्धारयितुं शक्यम् इत्युक्तं भाष्यकारैः। एवं खलु। तर्हि सर्वोपि तर्कः अप्रतिष्ठितः इति वेदान्तिना नोक्तं, चार्वाकेणैव उक्तं। तर्हि तर्केण किं क्रियते, अन्वयव्यतिरेकादिना किं क्रियते इति पृष्टे सम्भावना उत्पाद्यते। सा सम्भावना प्रत्यक्षप्रमाणस्य उपयुज्यते चेत् प्रत्यक्षप्रमाणदृढीकरणाय तद् उपयुज्यते इत्येव। इदानीं भवता किं वक्तव्यं, प्रत्यक्षप्रमाणम् आश्रित्य एकं तत्त्वं निर्धारणीयं। किं तत्त्वं, शरीरस्यैव चैतन्यं इति प्रत्यक्षप्रमाणेन निर्धारणीयमस्ति। तत्र चैतन्यं प्रत्यक्षं, शरीरं प्रत्यक्षम् इत्यस्तु। अनयोः सम्बन्धस्तु न प्रत्यक्षः वक्तुं शक्यते वा, शरीरचैतन्योः सम्बन्धोऽपि प्रत्यक्षो वा। प्रत्यक्षश्चेदपि तत्र विवादे सति न स्वीकर्तव्यं भवति। विवादस्तु कथं परिहरणीयः, यदा अन्यः वदति शरीरस्य चैतन्यं न इति वदति,
विवादे सति कथं त्वया परिहारः कर्तव्यः इति पृष्टे तर्केण खलु परिहारः कर्तव्यः। सः तर्कः कः इति पृष्टे क्लेशो भवति। मां प्रति उच्यमानस्तर्कः कः? शरीरे सति चैतन्यम् उपलभ्यते, शरीरे असति चैतन्यं नोपलभ्यते, तस्मात् शरीरस्यैव चैतन्यम् इति। अयमेव तर्कः मां प्रति त्वया वक्तव्यः। अहं वदामि शरीरे सति चैतन्यम् उपलभ्यते इत्युक्तं। शरीरे सत्यपि चैतन्यं नोपलभ्यते कदाचित्। सुप्तिमूर्च्छादिषु नोपलभ्यते, सुप्तौ मूर्च्छायां मृतौ च शरीरे चैतन्यं नोपलभ्यते, व्यभिचारः प्रदर्श्यते। तर्हि भवता किं वक्तव्यं? सामग्रीवैकल्यात् इति वक्तव्यं। सामग्रीवैकल्यात् इति वक्तव्यम्। अहं वदामि सामग्रीवैकल्यकृतं कृता अनुपलब्धिर्वा अथवा किं चैतन्यं शरीरस्य न इति कृत्वा अनुपलब्धिर्वा, चैतन्यं शरीरधर्मो न इति कृत्वा वा, दशाविशेषे शरीरस्य चैतन्य अनुपलब्धिः किं कृता इत्यत्र संशयः जायते। शरीरातिरिक्तः कश्चन स्वीकर्तव्यो वा इत्यत्र संशयः जनयितुं शक्यते। अन्ततो गत्वा अत्र व्याख्यानेष्वपि चार्वाकस्य सकाशे संशय एव जननीयः इति निरूपणं कृतं। चार्वाकं जेतुं संशयः उत्पाद्यते चेत् पर्याप्तं। प्रत्यक्षेण यद् निर्धारयितुं शक्यते इति त्वया उच्यते तन्नैव निर्धारयितुं शक्यते, तावदेव पर्याप्तम्। अनुमानम् उक्त्वा प्रयोजनं नास्ति। यथा अनुमानं सः न स्वीकरोति तर्हि तस्य कः निर्णयः इत्युक्ते प्रत्यक्षेण सर्वं निर्णयितुं शक्यते इति निर्णयः। प्रत्यक्षेण यद् निर्णीयते तत् स्वीक्रियते इति निर्णयः वर्तते खलु। तर्हि तादृशं तत्पक्षे स्थितं तं प्रति तत्पक्षे स्थितेन तेन सह यदा विवादः क्रियते तदा तस्य निर्णयं प्राप्तुम् अस्माभिः यत्नो न कर्तव्यः, न कर्तुं शक्यते। कुतः इत्युक्ते अन्यत् प्रमाणं यः न स्वीकरोति तं प्रति किं कर्तव्यं? तर्हि तेन सह विवादः कथं कर्तव्यः इत्युक्ते तस्य संशयो जननीयः। यत् किञ्चित् तेन निर्णीयते इत्युच्यते अयं निर्णयः न कर्तुं शक्यते, अयं निर्णयः कर्तुं न शक्यते, किं करणीयम्? एवमेव चार्वाकेण सह नियोजितव्यम् इति अत्र भाष्यकारैः अत्र निरूप्यमाणमस्ति। एवञ्च शरीरातिरिक्तः आत्मा समर्थनीयश्चेत् अनेके प्रकाराः भवन्ति स्वातन्त्र्येण। चार्वाकेण सह विवादं कृत्वा समर्थनीयं चेत् न शक्यते। न शक्यते इत्यस्य कोऽर्थः? प्रथमतः प्रत्यक्षम् एकमेव प्रमाणम् इति पक्षः भञ्जनीयः। प्रत्यक्षेण यद् निर्धार्यते त्वया इत्युच्यते तदपि निर्धारयितुं न शक्यते। एवञ्च संशये पातनीयः सः, तावता सः जितो भवति। तदीयोपि निर्णयः यदि निर्णयो न भवति तर्हि अस्माकं सकाशे तेन प्रष्टव्यं, शिशीभूय प्रष्टव्यं, तदा पश्यामः इत्येव। एवं तत्र जल्पकथायाम् इत्थमेव गन्तव्यम् इति मार्गः प्रदर्श्यते। यदि देहभावे भावात् देहधर्मत्वम् आत्मधर्माणां मन्येत ततो देहभावे अपि अभावात् तद्धर्मत्वम् एतेषां अतद्धर्मत्वं किम् एतेषां न मन्येत? इदानीं किं कृतं? संशयः जायते। देहसत्त्वे सत्त्वम् आलोच्य त्वया देहधर्मः इति उच्यते वा? तर्हि देहसत्त्वेपि असत्त्वम् आलोच्य देहस्य धर्मो न इत्यपि कुतो नोच्येत उच्यताम् इति। देहधर्मवैलक्षण्या ये हि देहधर्माः इत्युक्ते इदानीं सम्भावना जननीया। इदानीं संशयो जातः, देहधर्मो वा देहस्य धर्मः अतद्धर्मो वा तद्धर्मो वा अतद्धर्मो वा इति संशयो जातः। इदानीं सम्भावना एव जननीया। अतद्धर्मः इति पक्षे यदि सम्भावना जनयितुं शक्यते तत् त्वया स्वीकर्तव्यं भविष्यति। तदुच्यते ये हि देहधर्माः रूपादयः ते यावद्देहं भवन्ति। चैतन्यादीनां तत्र किं देहधर्मत्वं नास्ति इत्यत्र सम्भावना, अनुमानं तु सम्भावनाजननाय एव चार्वाकस्य सकाशे प्रयोक्तव्यं। चार्वाकेण सह विवादे सति अनुमानं प्रयोक्तव्यं। किमर्थं? सम्भावनाजननाय। सोऽपि प्रयुक्ते सम्भावनाजननाय इत्येव। तर्हि सम्भावनामादाय इदानीं चर्चा ज्ञायते खलु?
तर्हि अस्माभिः किमुच्यते इदानीं चैतन्यं देहधर्मो वा न वा इति सन्देहो जातः। न इति पक्षे संभावना उत्पाद्यते। कथं? ये तावत् देहधर्माः रूपादयः ते यावत् देहभाविनः दृश्यन्ते। चैतन्यं तु यदि देहधर्मः स्यात् तर्हि यावत् देहभावी स्यात्, परन्तु मध्ये मध्ये मूर्च्छादिदशायां सुषुप्तौ च चैतन्यं नोपलभ्यते। इति चैतन्यम् उपलभ्येत तर्हि तदनुसारेण चेष्टेत त्वयापि अङ्गीकर्तव्यं। यतः प्रत्यक्षप्रमाणवादिना त्वया सुषुप्तिदशायां मया किमपि न ज्ञातमिति खलु उच्यते त्वयापि। तर्हि स्वकीय अनुभवम् अनपलपमानेन त्वया सुषुप्तौ मम चैतन्यं नास्ति इति अवश्यम् अङ्गीकर्तव्यं। तर्हि शरीरे स्थिते सत्यपि चैतन्यं नोपलभ्यते इति कृत्वा रूपादिवैलक्षण्यां रूपादयः ये देहधर्माः तदपेक्षया वैलक्षण्यं चैतन्यादिषु ज्ञायते। चैतन्यं सुखं दुःखम् इच्छा द्वेषः इत्यादिषु ज्ञायते इति कृत्वा एते देहधर्माः न इति पक्षे संभावना जायते। तावदेव। ये हि देहधर्माः रूपादयः ते भवन्ति। मृतावस्थायां मूर्च्छावस्थायां सुषुप्त्यवस्थायां च न भवन्ति। देहधर्मास्ति रूपादयः अन्यच्च वैलक्षण्यं परैरुपलभ्यन्ते। देहस्य धर्माः सर्वेपि परैरुपलभ्यन्ते। अन्ततो गत्वा देहे छिद्यमाने वैद्यकैः उपलभ्यन्ते। इदानीं बहिर्नोपलभ्यते, अन्तः छिद्यतां देहः छिद्यतां तदा अन्तः उपलभ्यते। सर्वोपलभ्यते। देहधर्माः सर्वेपि उपलभ्यन्ते, यन्त्रद्वारा वा उपलभ्यन्ते। न तु तत्र सुखं दुःखम् इच्छा द्वेषः एतादृश उपलब्धाः वा केनचित् वैद्येन। सुखं वा दुःखं वा इच्छा वा द्वेषो वा उपलब्धो वा न उपलब्धः। सुखे सति यादृशी चेष्टा प्रायेण प्रसिद्धा तादृशी चेष्टा उपलभ्यते इति कृत्वा अयं सुखम् अनुभवति इत्यादिकं वदन्ति इदानीं वैद्येन। यन्त्रद्वारा किञ्चिदेवं क्रियते तर्हि सुखम् उपलभ्यते अस्यायि। मूर्च्छादिषु अवस्थासु परीक्षाम् एवं कुर्वन्ति यन्त्रद्वारा। एतत्तु सुखम् उपलभ्यते इति न। सुखे सति यादृशी चेष्टा सम्भाविता तदन्वयव्यतिरेकाभ्यां सूक्ष्मेक्षिकया गृहीत्वा तादृशी चेष्टा अनुमानमेव संभावना एव इत्येव। तस्मात् इदानीं किं जातं पश्यन्तु। देहधर्माश्च रूपादयः परैरुपलभ्यन्ते न तु आत्मधर्माश्चैतन्यस्मृत्यादयः। तर्हि एते चैतन्यादयः धर्माः यदि देहधर्माः स्युः तर्हि परैरपि उपलब्धव्याः। उपलभ्येरन् न तु उपलभ्यन्ते। तस्मात् देहधर्माः न इति पक्षे संभावना जायते इत्येव। अपि च सतिः तावत् देहे जीवदवस्थायाम् येषां भावः शक्यते निश्चेतुं न त्वसति अभावः। देहे सति एतेषां भावः त्वया निर्णेतुं शक्यते। देहाभावे एते सर्वे न भवन्ति इति कथं त्वया निर्धारितं मां प्रति? एवं न तं प्रति उच्यते अस्माभिः। भोः देहाभावे एते न भवन्ति इति उच्यते खलु। मां प्रति वक्तव्यं। मां प्रति वक्तव्यं। देहे सति एते सर्वे भवन्ति, देहाभावे न भवन्ति इति। तत्र अहं पृच्छामि देहाभावे एते न भवन्ति इति कथं त्वया ज्ञायते इति। त्वया कथं ज्ञायते इति। यदि भवन्ति तर्हि प्रत्यक्षं खलु प्रमाणं। न प्रत्यक्षीक्रियन्ते तस्मात् इति वक्तव्यं त्वया। देहाभावे न भवन्ति इति कथं त्वया वक्तव्यं? प्रत्यक्षविषयाः न भवन्ति अत एव कस्य इति पृच्छामि। कस्य? देहाभावे त्वमेव नासि किल। देहाभावे न भवन्ति त्वया कथं निर्णीतं? देहाभावे त्वमेव नासि। तर्हि देहाभावे ज्ञानेच्छादयो न भवन्ति। मम इदानीं ये ज्ञानेच्छादयः प्रवर्तन्ते ते देहस्य अभावे न भवन्ति। कथं न भवन्ति इति कथं निर्णीतं? प्रत्यक्षेण इति वक्तुं शक्यते वा? न शक्यते। यथा तस्यैव नष्टत्वात् येन गृहीतव्यं तस्यैव नष्टत्वादिति। एवं खलु। तर्हि तद् अभावस्तु प्रत्यक्षेण गृह्यते इति अभावग्राहकं प्रमाणं नास्ति। तर्हि किं वक्तव्यं? भावग्राहकं प्रमाणं नास्ति इति कृत्वा नास्ति इति निर्णेतव्यम् इत्येव। इदानीं परलोको नास्ति इति चार्वाकेण कथम् उच्यते?
परलोकस्य अभावः त्वया प्रत्यक्षेण निर्णीतो वा इति पृष्टे सः किं वदेत्? भोः परलोकस्य अभावः मया प्रत्यक्षेण गृहीतः इति न, परलोकः न गृहीतः तावता परलोकः नास्ति तावदेव, यत् प्रत्यक्षेण गृहीतं तदस्ति इत्येव वक्तव्यं। तदभावस्तु प्रत्यक्षेण गृह्यते इति न वक्तुं शक्यते। तर्हि देहाभावे एते न भवन्ति इति त्वया कथं निर्धार्यते इति त्वया वक्तव्यम्। तत्सर्वम् इदानीं चार्वाकेण न स्वीक्रियते। स्वर्गलोकं गत्वा कश्चित् आगतः इति तत् शास्त्ररीत्या नास्ति, पुराणरीत्या एव उच्यते, कथा एव। स्वर्गं गत्वा आगत्य विशिष्टज्ञानवन्तः कदाचित् उपदिशेयुः। विशिष्टज्ञानवन्तः अस्मृतस्मृतयः, अविनष्टसंस्काराः केचन योगिनः कदाचित् मया गत्वा आगतम् इत्यादिकं वदेयुः। जन्मान्तरं प्राप्य तत्र स्मृतिं प्राप्य कदाचित् वदेयुः। तत् चार्वाकस्य प्रमाणं न भवति। ये श्रद्धावन्तः तेषामेव प्रमाणं भवति। तेषामपि प्रमाणमिति न वक्तव्यं, विश्वासजननमेव। प्रमाणं न भवति, अस्माकमपि प्रमाणं न भवति। कथं प्रमाणं भवति? कश्चित् योगी आगत्य वदति मया जन्मान्तरे अस्मिन्नेव जन्मनि गत्वा आगमनं तु नाङ्गीक्रियते, कथामात्रं। तत् शास्त्ररीत्या न अङ्गीकर्तुं शक्यते। तादृशं माहात्म्यम् अस्ति इति उच्यते चेदपि अन्ततो गत्वा चार्वाकेण न स्वीक्रियते, अन्येनापि न स्वीक्रियते, प्रमाणमिति न स्वीकर्तुं शक्यते। तस्मिन् पुरुषे ये विश्वासवन्तः, सः कश्चित् योगेन शरीरान्तरं स्वीकृत्य गत्वा आगतवान् इति मन्यताम्। अनेन शरीरेण गतम् इति तु अयुक्तमेव। इदं शरीरं तादृशं योग्यं नास्त्येव कस्मिन्नपि काले। शरीरान्तरं स्वीकृत्य इति वक्तव्यं, कदाचित् समर्थनीयं चेत्, योगशास्त्ररीत्या समर्थनीयं चेत् शरीरान्तरं स्वीकृत्य तल्लोक उचितं शरीरं स्वीकृत्य गत्वा आगतम् इति वक्तव्यं। तल्लोक उचितं शरीरं स्वीकृत्य इति तादृशकल्पने बीजं नास्ति भवति। तथा यत् सर्वं कथायां यादृशं वर्णनं तत्सर्वं कल्पयितुं क्लिष्टमेव। तावद्दूरं कल्पनीयमिति नास्ति, केनापि आस्तिकेनापि कल्पनीयं नास्ति। तदभावे किम् आस्तिक्यम् अपगच्छति वा? तथाविधकथायाः यथा वर्णनं तथैव अस्वीकारे किं किं न छिन्नं, किमपि छिन्नं नास्ति। तत्र मृदुहृदयाः ये भवन्ति तेषां किमपि कालुष्यं स्यात्, अतः तान् प्रति तथा न वदामः तावदेव, किमपि नास्ति। अतः विशिष्य तत् प्रमाणत्वेन उपन्यसितुं न शक्यते। एतत् सर्वम् अर्थवादमात्रमित्येव सः झटिति वदिष्यति। तस्मिन् काले कश्चित् इदानीन्तनकाले कश्चित् आगतः अहमेव भगवदवतारः इति कश्चित् स्वीकरोति वा? स्वीकरोति वा? न स्वीकरोति। स्वीकर्तव्यमिति तत्र किं प्रमाणं? पञ्चकोऽपि स्यात्। कथं ज्ञायते? कथं ज्ञायते? कश्चित् अहमेव भगवदवतारः इति उक्तवान्, असत्यमिति कथं भवता ज्ञायते? केन लिङ्गेन ज्ञायते? न ज्ञातुं शक्यते। यत्किञ्चित् अनुचितं क्रियमाणमस्ति, भगवता कृष्णेन अनुचितं कृतमस्ति, मयापि अनुचितं क्रियते। भगवदवतारत्वान् मम कश्चिदपि दोषो नास्ति इत्युक्ते भवता किं क्रियते? लोकरीत्या मया वर्तितव्यमिति नास्ति, अहं भगवान् अस्मि। लोकरीत्या मया वर्तितव्यमिति नास्ति, मम पुण्यपापे नस्तः इति। तर्हि त्वया सुखदुःखानुभवः कथं क्रियते इति पृष्टे, सुखदुःखादिकं त्वया कथं प्राप्यते इति पृष्टे, मया सुखदुःखादिकं न प्राप्यते, तव भ्रान्तिमात्रम् इति। नित्यानन्दं पृच्छतु, सः सम्यक् वदिष्यति। तव भ्रान्तिः मम सुखदुःखादिकमस्ति इति, किमपि नास्ति इति, मया पुरतः किमपि न दृश्यते इति वदति, समस्तं दृश्यते इति वदति। तर्हि उच्यताम् अमेरिकादेशे किं प्रवर्तते इति, त्वां प्रति मया किमर्थं वक्तव्यमिति वदति। तत् श्रोतुं तव पुण्यं नास्ति इति वदति। एवं स्थितस्य परिहारो नास्ति। अतः निर्णेतुं न शक्यते, सः भगवदवतारं न इति निर्णेतुं न शक्यते। प्रमाणेन निर्णीयतां नैव शक्यते, तदवगन्तव्यम्। अतः एतत् सर्वं तावदेव। अतः अपौरुषेण वाक्येन यत् प्रतीयते तत् स्वीकर्तव्यम्, अथवा
एतत् किमर्थं स्वीकर्तव्यम् इत्युक्ते प्रत्यक्षेण निर्णेतुं न शक्यते लोकव्यवस्था निर्णेतुं शक्यते चेत् तावदेव सन्तोष्टव्यम् आसीत् न शक्यते अन्यानि प्रमाणानि अपेक्ष्यन्ते सर्वम् आलोच्यैव निर्धारयितुं शक्यते समयः गतः अनन्तरम् अनुवर्तयामः यतोहि सः सामान्यविषयः अयं बहु विचारयितुं शक्यते अस्तु विचारणीयं च सम्यक् विचारणीयः विषयः प्रसङ्गादागतमिति कृत्वा त्यक्तुं न शक्यते